नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातोऽनुप्रश्नाः उता विद्वानमुं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता सोकामयत बहुस्यां प्रजायेयेति सतपोतप्यत सतपस्तप्त्वा इदं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं चानृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येतश्लोको भवति इति अनुवाकः। तत्र इदानीम् आदौ असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य इति एवं तत्र आनन्दमयपर्यायः ततः समाप्यते। षष्ठः अनुवाकः आरभ्यते। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् असन्नेव असत्समः एव यथा असन् अपुरुषार्थसम्बन्धी एवं सः भवति अपुरुषार्थसम्बन्धी कोऽसौ यः असदविद्यमानं ब्रह्म इति वेद विजानाति चेत् यदि तद्विपर्ययेण यत् सर्वविकल्पास्पदं सर्वप्रवृत्तिबीजं सर्वविशेषप्रत्यस्तमितमपि अस्ति तद्ब्रह्मेति वेद चेत् कुतः पुनराशङ्का तन्नास्तित्वे व्यवहारातीतत्वं ब्रह्मणः इति ब्रूमः। अधुना तत्र ब्रह्मणः सर्वसमत्वात् अर्थात् ब्रह्मणः सर्वकारणत्वमुच्यते किञ्च ब्रह्मणः सर्वव्यापकत्वमपि उच्यते। तर्हि सर्वव्यापकत्वे ब्रह्मणः सर्वसमत्वम् आगतम् सर्वकारणत्वादेव ब्रह्मणः सर्वसमत्वमपि आयाति यतः कारणं कार्येषु सर्वत्र अनुगच्छति अतः कार्येषु नाम सर्वकार्यापेक्षया समं भवति कारणम्। तदानीं तत्र सर्वसमानत्वादेव सर्वसमत्वादेव
तद्विषये कदाचित् शङ्का भवति। सामान्यतया अनुभूयते, विशेषतया नानुभूयते इत्यत एव तस्य अस्तित्वनास्तित्वविषयकसंशयः भवति। इत्यतः ब्रह्मणः विषये नास्तित्व आशंका या भवितुमर्हति, तस्याः आशंकायाः निराकरणार्थमेव श्रुतिः इतः परं ब्रह्मणः अस्तित्वं दृढीकर्तुं, यद्यपि सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र ब्रह्मणः सद्रूपत्वं प्रतिपादितं, ब्रह्म वर्तते इति प्रतिज्ञातं, किन्तु अधिकारिणां पुनरपि अत्र आशंका भवितुमर्हति इत्यत्र हेतून् प्रदर्श्य तादृश आशंकायाः अवसरो न वर्तते इति प्रतिपादयितुञ्च अयं भागः आरब्धः अस्ति। तर्हि श्रुतिर्वदति असन्नेव स भवति असद्ब्रह्मेति वेद चेत्। प्रथमं ब्रह्मणः निराकरणं ये कुर्वन्ति तेषां विषये उच्यते। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् इत्यनेन तद्विपरीततया यः ब्रह्म अस्तीति विजानाति तस्य फलमपि वदति। सन्तमेनं ततो विदुरिति इति अस्तित्वनास्तित्वयोः विषययोः या आशंका भवति तस्याः आशंकायाः निवारणार्थम् इदमुच्यते। तत्र किमुक्तम्? असन्नेव स भवति। प्रथमं फलमुच्यते। कस्य? असद्ब्रह्मेति वेद चेत्। यः ब्रह्म असदिति वेद, यः ब्रह्म यदि असदिति वेद चेत् किं भवति? सः असन्नेव भवति इति अन्वयः। तथा च असन्नेव इत्यस्य कोऽर्थः? असत्समः इत्यर्थः। असत्सम एव भवति सः। असत्समः नाम तुच्छसमः इत्यर्थः। तुच्छं नाम शशशृङ्ग। तस्य उदाहरणार्थं नाम यत् कदापि त्रिष्वपि कालेषु जगति न वर्तते, न भासते च, तदेव असत्शब्दार्थः। तद्वस्तुतः शब्देन वक्तुं न शक्यते, तथापि बोधार्थं किञ्चित् विकल्प्यते, तदेव विकल्पः इत्यपि उच्यते। केवलं शब्दप्रयोगः क्रियते, किन्तु तस्य अर्थः कोऽपि न भवति। अर्थो नाम यथा व्यवहारे अस्माभिः प्रायः शब्दाः प्रयुज्यन्ते, किन्तु तेषां सर्वेषामपि शब्दानां कश्चन अर्थः इति भवति। बाह्यपदार्थः कश्चन भवति, बाह्यो वा आन्तरो वा कश्चन पदार्थस्तु भवति, यश्च अनुभववेद्यः। किन्तु अत्र तावत् असदिति शब्दस्य अर्थः कः इति चेत् त्रिष्वपि कालेषु तन्नास्ति, किञ्च अस्तीत्यपि न भासते, तदेव असत्। त्रिकालाबाध्यत्व वैलक्षण्यं वर्तते, किञ्च क्वचिदपि उपादौ तत्र सत्त्वेन प्रतीत्यर्हतापि तस्य नास्ति। ईदृशम् असत्। तत् उदाहरणं किमिति चेत् गगनकुसुमं यत् कदापि नास्ति लोके, अस्तीत्यपि ज्ञानविषयत्वं तत्र न भवति, न प्रतीयते। नास्ति न प्रतीयते, तदेव असत्। यथा गगनकुसुमं। गगनकुसुमम् अस्तीति भ्रान्तिरपि न भवति। यथा वन्ध्यापुत्रः अत्यन्तं विरुद्धः, वन्ध्यापुत्रः इत्युच्यते। वन्ध्या चेत् पुत्रो न भवति, पुत्रश्चेत् सा वन्ध्या न भवति। तर्हि एवं रूपेण असम्बद्धयोः द्वयोः मेलनेन अस्माभिः असत् पदार्थः उच्यते बोधनार्थम्। वस्तुतः सः पदार्थो नास्ति, केवलं विकल्प्यते। तथा च एवं रूपेण अत्र इदानीम् असत्शब्दस्य कोऽर्थः? असत्शब्दस्य तत्र अभावः इत्यर्थः। त्रिष्वपि कालेषु अत्यन्ताभावः यस्य अनुभूयते। यथा शशशृङ्गं त्रिष्वपि कालेषु न वर्तते, इदानीं शशशृङ्गमस्ति, पूर्वम् आसीत्, अग्रे भविष्यति इति त्रिष्वपि कालेषु तस्य वर्तमानत्वं नास्ति। यः ब्रह्म नास्तीति वदति, ब्रह्म नास्तीति यः चिन्तयति, ब्रह्म असदिति यः चिन्तयति, सः स्वयमेव असद् भवति।
कोऽर्थः? असन्नेव स भवति इत्यस्य असन्नेव तत् स असत् सम एव इत्यर्थः। यथा वन्ध्यापुत्रः तद्वत् सः भवति। यथा असन् अपरुषार्थसम्बन्धी एवं सः भवति अपरुषार्थसम्बन्धी। अत्र यः चिन्तयति सः असन्नेव भवति इति कथम् इति चेत् अपरुषार्थसम्बन्धी भवति इत्यर्थः। अपरुषार्थसम्बन्धी नाम यथा ब्रह्मैव नास्तीति यदि उच्यते तदानीं सर्वेषामपि ब्रह्मस्वरूपत्वादेव यदि स्वरूपमेव न वर्तते तर्हि तस्य फलभाक्तृत्वमपि न भवति, फलभोक्तृत्वमपि न सम्भवति, क्रिया न सम्भवति, तस्य व्यवहारोऽपि न सम्भवति। तर्हि इदानीम् एते सर्वेपि धर्माः कुत्र भवन्ति? असति भवन्ति। यथा असति क्रिया न भवति, असति व्यवहारः न भवति, एवमेव असतः असति भोगोऽपि न सम्भवति। तद्वदिदानीम् अस्यापि भवति। तुच्छतुल्यत्वम् आयाति, असत्तुल्यत्वम् आयाति। पुरुषार्थः पुरुषेण यदर्थ्यते तस्य भोगस्य सम्बन्धोऽपि न भवति। अतः यथा असन् अपरुषार्थसम्बन्धी, यथा वन्ध्यापुत्रस्य अनुभवो न वर्तते, भोगो न वर्तते, क्रियाकलापाः न वर्तन्ते, व्यवहारो न वर्तते, तद्वत् सः भवति अपरुषार्थसम्बन्धी। बन्धो वा मोक्षो वा द्वयमपि न भवति तस्य, अर्थात् वर्तमानत्वमेव न स्यात् तस्य, वर्तमानत्वेन ग्रहणमपि न स्यात्। अतः अपरुषार्थसम्बन्धी भवति। कः असौ इति चेत् यः असदविद्यमानं ब्रह्मेति वेद विजानाति चेत् यदि, यदि इति तत्र श्रुतिः वदति, यदि सः एवं जानाति। कथं जानाति? अविद्यमानं ब्रह्म इति, असद् ब्रह्म इत्यस्य कोऽर्थः? ब्रह्म अविद्यमानम् अभावरूपम् इति यः जानाति, यः असदविद्यमानं ब्रह्मेति वेद, वेद नाम विजानाति चेत् यदि, यदि यदि चेद् वेद तर्हि असन्नेव स भवति, असत्तुल्यः सः भवति। अनन्तरं तद्विपर्ययेण असत्तुल्यः नाम इदानीं किमुक्तं? भोगादि असम्बन्धः भवति तस्य इत्यर्थः, व्यवहारादिकं न भवति इत्युक्तम्। तद्विपर्ययेण, तद्विपर्ययेण नाम यः ब्रह्म अस्तीति वेद इत्यर्थः। पूर्वतन ज्ञानं यदस्ति ब्रह्म नास्ति इति, ब्रह्मविषयक असद्बुद्धिः, इदानीं ब्रह्मविषयक सद्बुद्धिः। ब्रह्म वर्तते, ब्रह्म अस्ति, ब्रह्म सद्रूपं, ब्रह्म सत् इत्येवं यः जानाति, तद्विपर्ययेण ब्रह्म अस्तीति यो जानाति, यत् सर्वविकल्पास्पदं सर्वप्रवृत्तिबीजं सर्वविशेषप्रत्यस्तमितमपि अस्ति तद्ब्रह्म इति वेद चेत्। कीदृशं ब्रह्म अस्ति? ब्रह्म अस्तीति तावन्मात्रमेव न, अपि तु सर्वविकल्पास्पदं ब्रह्म अस्तीति कथं ज्ञायते? लिङ्गेन ज्ञायते। किं लिङ्गं तत्र अस्तित्वे, ब्रह्मणः अस्तित्वे किं लिङ्गम् इत्युक्ते जगदेव लिङ्गं भवति, जगदेव तस्य सूचकं भवति। ब्रह्म अस्तीत्यत्र किं प्रमाणं? श्रुतिः प्रमाणं, किन्तु प्रत्यक्षादिप्रमाणेषु किं प्रमाणं भवितुमर्हति इति चेत् अनुमानं प्रमाणं भवितुमर्हति। कुतः? कार्यं जगत् कार्यरूपं दृष्टं, सावयवं दृष्टं, एवमेव जायते इति दृष्टं। जायते दृष्टम् इत्यस्य अर्थः प्रतिक्षणं जायते नश्यति, अतः षड्विधभावविकार साहित्यम् अत्र दृश्यते जगति। ईदृशस्य जगतः किञ्चित् कारणम् अस्त्येव इति अनुमातुं शक्यते। कुतः? यज्जायते तस्य, यज्जायते तत् सकर्तृकं, यत् कार्यं तत् सकर्तृकं, तर्हि कर्ता कश्चन स्यादेव। तर्हि अचेतनस्य जगतः स्वयमेव सृष्टिर्भवितुं नार्हति इत्यतः चेतनकर्तृकसृष्टिः अत्र अनुमीयते। तथा च इदं जगत् अचेतनम् इत्यतः चेतन कर्तृकत्वं ज्ञायते, तच्च चैतन्यमेव ब्रह्म इति ज्ञायते। अतः जगद्दृष्ट्वा ब्रह्मणः अनुमानमपि कर्तुं शक्यते। श्रुतिस्तु अस्त्येव। तथा च जगत् वर्तते इत्यतः
जगतः बाध्यमानत्वं श्रुत्या बोध्यते बाध्यमानं च जगत् मिथ्या मिथ्यापदार्थः अधिष्ठानं विना न भासते अतः प्रपञ्च मिथ्याभूतस्य प्रपञ्चस्य अधिष्ठानत्वेन रूपेण ब्रह्म वर्तते इति ज्ञायते तथा तदेव उक्तं यत् सर्वविकल्पास्पदं विकल्पो नाम अत्र द्वैतप्रपञ्च आस्पदं नाम अधिष्ठानत्वम् आश्रयत्वं तर्हि सर्वद्वैतरूपप्रपञ्चस्य विकल्पस्य अधिष्ठानरूपं ब्रह्म वर्तते इति ज्ञायते इत्यर्थः इदमेव लिङ्गं भवति ब्रह्मणः यत् सर्वविकल्पास्पदं सर्वप्रवृत्तिबीजं द्वितीयं विशेषणमुच्यते ब्रह्मणः सर्वप्रवृत्तिबीजमिति सर्वप्रवृत्तिबीजं नाम कोऽर्थः लिङ्गान्तरमुच्यते हेत्वन्तरमुच्यते तथा च प्रथमहेतुः कः अस्ति सर्वविकल्पास्पदत्वात् इति तथा च सर्वविकल्पो नाम अत्र जगदित्यर्थः आस्पदशब्देन अधिष्ठानत्वमुक्तं तेन किं ज्ञायते जगत् सदधिष्ठानं कुतः कल्पितत्वादिति हेतु जगत् कल्पितमस्ति नेहना नास्ति किंचन इत्यादि श्रुत्या ज्ञायते अतः जगत् कल्पितत्वात् सदधिष्ठानं सदधिष्ठानं नाम यद्यत् कल्पितं तत्सर्वं साधिष्ठानकम् इति व्याप्ति साधिष्ठानम् इति वा अतः साधिष्ठानम् इति अत्र साध्यं हेतुः कः इति चेत् कल्पितत्वं तत्र दृष्टान्तः कः रज्जुसर्पादिवत् यथा रज्जुसर्पः कल्पितः अत एव रज्जु अधिष्ठानकः तद्वत् जगदपि कल्पितं बाध्यमानत्वात् श्रुत्या बाध्यमानत्वात् अत एव जगदपि सदधिष्ठानकम् इति ज्ञायते इति प्रथम अनुमानमुक्तम् तथा च एवं रूपेण कल्पितत्वेन हेतोः ब्रह्मणः वर्तमानत्वं ज्ञायते जगतः कल्पितत्वेन हेतोः इत्यर्थः द्वितीय हेतुः उच्यते तदेव लिङ्गम् इत्युच्यते किं तत् सर्वप्रवृत्तिबीजं सर्वप्रवृत्तिबीजं नाम सर्वसृष्टिकर्तृ इत्यर्थः पूर्वं किमुक्तं जगद्दृश्यते तच्च जगत् श्रुत्या बाध्यते बाध्यमानस्य च जगतः अधिष्ठानं विना भासः न सम्भवति इति कृत्वा सर्वस्यापि भ्रमस्य साधिष्ठानकत्वनियमात् जगद्रूप भ्रमस्यापि अधिष्ठानं किञ्चित् सद्रूपं किञ्चित् स्यात् सद्रूपं नाम सत्यरूपम् इत्यर्थः यतः अधिष्ठानस्यापि असत्यत्वे शून्यवादप्रसङ्गः तथा तु न भवति यत्र यत्र भ्रम यदा यदा भ्रम तदा तदा सत्ये अधिष्ठाने एव अनृतस्य आरोपः भवति अतः जगद्रूप जगति बाध्यमानत्वमिति धर्मो वर्तते इत्यतः तेन धर्मेण जगतः किञ्चित् सद्रूपम् अधिष्ठानं वर्तते इति ज्ञायते इति प्रथमम् द्वितीयं किमिदानीं सर्वप्रवृत्तिबीजम् इति विशेषणं तत्र सर्वप्रवृत्ति सर्वेषामपि प्रवृत्तिः प्रवृत्तिर्नाम सृष्टिः तथा च सर्वेषामपि सृष्टिकर्तृब्रह्म इति ज्ञायते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यपि संविशन्ति इत्यादि वाक्यैः किं ज्ञायते सर्वविषयककर्तृत्वं ब्रह्मणि वर्तते इति ज्ञायते तथा च जगतः कार्यत्वमपि ज्ञायते जनिमत्वात् अथवा विकारवत्वात् हेतोः न केवलं तत् श्रुत्यापि ज्ञायते यथा तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः आकाशाद्वायुः इत्यादिभिः समग्रस्य जगतः सृष्टिः उच्यते तथा च एवं रूपेण जगति कार्यत्वं ज्ञायते ब्रह्मणः कारणत्वमपि ज्ञायते तथा च क्षित्यादिकं तत्र अनुमानेनापि इदं वक्तुं शक्यते जगति कार्यत्वमस्ति चेत् सत्कर्तृकत्वं तस्य स्यात् चेतनकर्तृकत्वं तस्य स्यात् इति तथा च क्षित्यादिकं चेतनकर्तृकं कार्यत्वात् घटवत् इति द्वितीयम् अनुमानं तथा च सर्वजगत्कर्तृकत्वेन रूपेण तत्र इतोपि बहूनि अनुमानानि अपेक्षितानि भवन्ति एतावता किं निषिद्धम् इत्युक्ते किञ्चित् चेतनं कारणम् अस्ति इति सिद्धं तदेव चेतनं ब्रह्म इति निश्चीयते
तथा च इदं द्वितीयं लिङ्गं भवति। तर्हि इदानीं सर्व अधिष्ठानत्वेन रूपेण इति प्रथमं लिङ्गं। द्वितीयं लिङ्गं भवति जगत्कर्तृत्वेन लिङ्गेन ब्रह्म ज्ञायते। तृतीयं लिङ्गं किं भवति तदुच्यते सर्वविशेषप्रत्यस्तमितमपि अस्ति तद्ब्रह्म, अर्थात् सर्वेषामपि लयाधारत्वेन इदानीम् उच्यते। पूर्वं द्वितीयहेतुः कः उक्तः? सर्वकर्तृकत्वमिति हेतुः उक्तः। इदानीम् उच्यते सर्वलयाधारत्वम्। पूर्वं तु सृष्टिद्वारा कारणत्वं प्रतिपादितम्, इदानीं लयाश्रयत्वेन रूपेणापि ब्रह्मकारणत्वं जगतः उच्यते। जगत् लीयते, कुत्र लीयते इति चेत् ब्रह्मणि लीयते। एतेन किं ज्ञायते? ब्रह्म जगत्कारणम् इति ज्ञायते। कथं? यतः यद्यत्र लीयते तत्तस्य कारणम् इति व्याप्ति। यत्र यस्य लयो भवति तदेव तस्य कारणं। यथा कथञ्चित् जन्म तु निमित्तकारणादपि भवति, अर्थात् घटस्य जन्म मृत्तिकातः भवति इति तु सत्यम्, अत एव मृत्तिका उपादानकारणं। किन्तु निमित्तकारणम् इत्यपि तत्र अस्ति किञ्चित् मृत् भिन्नं। किं तत्? कुलालः। तर्हि कुलालेनापि तत्र घटः जायते, किन्तु लयस्तु कुलाले न भवति। लयः कुत्र भवति? मृत्तिकायामेव भवति। अतः इदमस्य उपादानकारणम् इति कथं ज्ञायते? यस्मादुत्पद्यते यत्र च लयं प्राप्नोति तत्तस्य उपादानकारणम् इति निश्चप्रचम्। अतः अत्र ब्रह्मणः उत्पद्यते इत्युक्ते सति कदाचित् तस्य प्रकृतिभावः न ज्ञायेत, निमित्तकारणत्वमेव गृह्येत इति कृत्वा सर्वत्रापि तत्र श्रुतिषु ब्रह्मणः न केवलं जगज्जन्मकारणत्वम् अपि तु जगल्लयकारणत्वमपि प्रतिपाद्यते। तेन ब्रह्मणः अभिन्ननिमित्तोपादानत्वं सङ्गृहीतं भवति। अतः लयं दृष्ट्वैव ब्रह्म जगतः उपादानकारणमिति निश्चीयते। अतः यथा इदानीं घटः कुलाले न लीयते, अपि तु स्व उपादानकारणे एव लीयते, तद्वत् अथवा उपादानकारणस्य कारणे एव कदाचित् साक्षात् पृथिव्यां लीयते। यथा वृक्षाः पुनः बीजं न भवन्ति, किन्तु मृत्तिकायां नश्यन्ति, लयं प्राप्नुवन्ति, अर्थात् स्वकारणपरम्परायामेव तेषां लयः। इत्यतः ब्रह्मणि एव लीयमानत्वादपि हेतोः जगल्लयाधारं किञ्चिद्वर्तते तच्च ब्रह्म इति ज्ञायते इत्यर्थः। तथा च एवं रूपेण ब्रह्मणः अभिन्ननिमित्तोपादानकारणत्वादेव हेतोः ब्रह्म वर्तते इति ज्ञायते। अनन्तरं सर्वविशेषप्रत्यस्तमितमपि अस्ति तद्ब्रह्म। सर्वविशेषप्रत्यस्तमितमपि अर्थात् सर्वे विशेषाः प्रत्यस्तमिताः यस्मिन् इति तत्र सर्वप्रत्यस्तमितं ब्रह्म इत्यर्थः, सर्वलयाधारम् इत्यर्थः। सर्वेपि विशेषाः प्रत्यस्तमिताः, प्रत्यस्तमिता नाम विलीनाः इत्यर्थः, विलीनाः यस्मिन् इति विग्रहः। तथा च सर्वलयाधारं ब्रह्म इति ज्ञातं भवति। सर्वविशेषप्रत्यस्तमितमपि अस्ति तद्ब्रह्म इति वेद चेत् एवं रूपेण हेतुत्रयेण यः ब्रह्म वर्तते इति जानाति इति आगतम्। तस्य फलं किं तदुच्यते। तद्ब्रह्मेति वेद चेत् इदानीं मध्ये प्रश्नः, तत्र फलं तु अग्रे उच्यते सन्तमेनं ततो विदुरिति। तन्मध्ये इदानीम् आशङ्का, कुतः ब्रह्म अस्ति चेत् इति आशङ्का क्रियते। अत्र आशङ्कायाः बीजं किं, संशयबीजं किम् इति प्रश्नः। कुतः पुनराशङ्का तन्नास्तित्वे? ब्रह्म नास्ति इति किमर्थं सः जानाति? ब्रह्म नास्ति इत्यत्र ब्रह्म अस्ति वा न वा इति संशयः कुतः उत्पद्यते? पूर्वमेव सत्यं ज्ञानमनन्तं ब्रह्म इति उक्तत्वात् ब्रह्मणः सद्रूपत्वं ब्रह्म वर्तते इति च प्रतिज्ञातत्वात् कुतः संशयः? तदानीमुच्यते व्यवहारातीतत्वं ब्रह्मणः इति ब्रूमः। तर्हि आशङ्कायाः बीजं किम् इति चेत् ब्रह्मणः व्यवहारातीतत्वमेव। अर्थात् यद्यपि श्रुत्या उच्यते ब्रह्म वर्तते इति, सत्यं ज्ञानमनन्तं ब्रह्म इति लक्षणमपि उक्तं, किन्तु ब्रह्म व्यवहारविषयं न भवति।
व्यवहारविषयो न भवति इत्युक्ते अनुभवः अपि तस्य प्रकृष्टतया न भवति, शब्दादिगोचरत्वमपि तस्य नास्ति। तेन किं ज्ञायते? यदि स्यात् तर्हि व्यवहारविषयः स्यात्। यथा घटः, ब्रह्म तु व्यवहारविषयो न, अत एव ब्रह्म नास्ति इति निर्णयः भवितुमर्हति। इति कृत्वा ब्रह्मण इदानीं ब्रह्मणः विषये संशयः। श्रुतिस्तु वदति, किन्तु व्यवहारविषयत्वं तु तस्य नास्ति, अनुभवविषयत्वं तस्य नास्ति। इदानीं संशयः, ब्रह्म अस्ति न वा? श्रुत्या उक्तम् इत्येतावता इदानीं दृढता नायाति मनसि। एवमपि शङ्का भवितुमर्हति, व्याप्तिः एवमपि भवितुमर्हति, दुष्टहेतुः यद्यपि, तथापि शङ्का तु भवितुमर्हति। किमिति? यत् यः व्यवहारविषयो न, सः नास्ति। यथा शशशृङ्गम्, शशशृङ्गस्य व्यवहारविषयत्वं नास्ति, अत एव शशशृङ्गं नास्ति। तद्वत् ब्रह्मापि इदानीं ब्रह्मण्यपि व्यवहारविषयत्वं न वर्तते, अत एव ब्रह्मापि नास्ति इति कदाचित् कस्यचन संशयः भवितुमर्हति। तदेव उच्यते व्यवहारातीतत्वं ब्रह्मणः इति ब्रूमः। कुतः ब्रह्म अस्ति न वा इति संशयः? ब्रह्मणः व्यवहार अविषयत्वमेव हेतुः। व्यवहार अतीतत्वं ब्रह्मणः इति ब्रूमः इत्यर्थः। तथा च लोकबुद्धिमनुसृत्य इयमाशङ्का अत्र क्रियते। यथा शशशृङ्गं व्यवहारविषयो न, तद्वदत्र ब्रह्मापि व्यवहारविषयो न, अत एव यथा शशशृङ्गं व्यवहारविषयत्वाभावे शशशृङ्गस्याप्यभावः, तद्वदेव अत्र ब्रह्मणः अपि व्यवहारविषयत्वाभावः, ब्रह्मणः अपि अभावः इति कस्यचन बुद्धिः भवितुमर्हति। व्यवहारविषये हि वाचारम्भणमात्रे अस्तित्वभाविता बुद्धिः तद्विपरीते व्यवहारातीते नास्तित्वमपि प्रतिपद्यते। व्यवहारविषये हि एतावता व्यवहारविषयत्वं यस्य वर्तते तस्य अस्तित्वं वर्तते इति नार्थः, किन्तु भासमानत्वं तु वर्तते, मिथ्यात्वं वा वर्तते। तथा च तदेव उच्यते व्यवहारविषये हि यो यः व्यवहारविषयः स सर्वोऽपि वाचारम्भणमात्रे अस्तित्वभाविता बुद्धिः तद्विपरीतेन व्यवहारातीते नास्तित्वमपि प्रतिपद्यते। इत्युक्ते व्यवहारविषये हि वाचारम्भणमात्रे, व्यवहारविषयत्वं सर्वमपि वाचा आरभ्यते मात्रम्। एवं खलु वाचारम्भणं विकारः नामधेयं मृत्तिकेत्येव सत्यम् इत्यादिभिः किं ज्ञायते? वाचारम्भणमात्रे केवलं वाचा आरभ्यते मात्रं, तदेव तस्य स्वरूपं मिथ्यात्वम् इत्यर्थः। तादृशे अस्तित्वभाविता बुद्धि, प्रपञ्चो वर्तते, घटो वर्तते, रज्जुसर्पो वर्तते इत्यादि अस्तित्वभाविता या बुद्धिः, सा बुद्धिः तद्विपरीते व्यवहारातीते, अर्थात् एवमेव बुद्धिः अन्यत्र न भवति। अन्यत्र नाम यः व्यवहार अविषयः तद्विषये एवं न भवति। व्यवहारातीते नास्तित्वमपि प्रतिपद्यते। यथा यः व्यवहारविषयः तद्विषये अस्तित्वबुद्धिः, व्यवहारातीतं यत् वन्ध्यापुत्रादिकं तस्मिन् विषये तु तस्य अभावबुद्धिः इति द्वयमपि वर्तते। तर्हि इदानीं ब्रह्म एवं रूपेण व्यवहारविषयो वा अविषयो वा? ब्रह्म तु व्यवहार अविषयः। यः ब्रह्म व्यवहार अविषयः सः नास्त्येव, असदेव। अतः ब्रह्मापि व्यवहार अविषयः इति कृत्वा ब्रह्मणः अपि असत्वम् इति भवितुमर्हति। उदाहरणपुरस्सरं तस्य विवरणं कुर्वन्ति। यथा घटादिः व्यवहारविषयतया उपपन्नः सन् तद्विपरीतः असन् इति प्रसिद्धम्। व्यवहारविषयत्वं कस्य वर्तते? घटादीनां वर्तते। तर्हि घटादयः सन्ति, कार्ये अनुगताः भवन्ति, तथा च तानि उपयुज्य कार्याणि सम्पादयितुं शक्यन्ते, प्रयोजनं प्राप्तुं शक्यते। तर्हि घटादयः सन्ति इत्युक्ते अस्तित्वेन घटादयः प्रसिद्धाः। तद्विपरीताः ये भवन्ति वन्ध्यापुत्रादयः ते असत्त्वेन प्रसिद्धाः। अतः यथा घटादिः व्यवहारविषयतया उपपन्नः सन् तद्विपरीतः असन् इति प्रसिद्धम्। एवं तत्सामान्यात् नाम व्यवहार अविषयत्वसामान्यात् इहापि नाम ब्रह्मविषयेपि
स्याद् ब्रह्मणः नास्तित्वप्रत्याशङ्का। तर्हि व्यवहार अविषयत्वमिति हेतुनैव ब्रह्मणः अपि नास्तित्वप्रत्याशङ्का भवितुमर्हति। तस्मादुच्यते अस्ति ब्रह्मेति चेद्वेद इति। अतः एवं रूपेण शङ्काबीजं वर्तते इत्यतः एव अस्ति ब्रह्म इति चेत् वेद, अस्ति ब्रह्म इति वेद चेत् इति संशयमुखेन उच्यते। यदि कश्चन ब्रह्म अस्तीति निश्चयेन जानाति चेत् इत्यर्थः। किं पुनः स्यात् तदस्तीति विजानतः तदाह। एवं रूपेण ब्रह्मविषयक आशंका भवितुमर्हति। अत एव तन्निराकरणाय अग्रे उच्यते किमिति। किं पुनः स्यात् तदस्तीति विजानतः तदाह सन्तं विद्यमान ब्रह्मस्वरूपेण परमार्थ सदात्मापन्नम् एवं विदं विदुः ब्रह्मविदः। ततः तस्मात् अस्तित्ववेदनात् सः अन्येषां ब्रह्मविद्विज्ञेयो भवति इत्यर्थः। सन्तमेनं ततो विदुरिति इति तस्य उच्यते फलम्। तस्य विवरणं किं पुनः स्यात् अस्तीति विजानतः। तर्हि अस्ति ब्रह्म इति यः जानाति तस्य किम् इति चेत् सन्तं विदुः। ततः सन्तम् एनं विदुः। सन्तं नाम विद्यमान ब्रह्मस्वरूपेण परमार्थसदात्मापन्नम् एनम् एवं विदं विदुः ब्रह्मविदः। यः ब्रह्म अस्तीति निश्चप्रचं जानाति स ब्रह्मैव इति ब्रह्मज्ञानिनो वदन्ति इत्यर्थः। ब्रह्मविद् ब्रह्मैव भवति इत्यादि रूपेण यः ब्रह्म अस्तीति जानाति तत् ब्रह्म सर्वव्यापकमिति जानाति। अनन्तरम् अत एव आत्मा भिन्नतयापि अनुभवति, सर्वात्मभावं प्राप्नोति। तर्हि अवश्यं सः ब्रह्मैव इति ब्रह्मविदः विदुः। ब्रह्मविदः एवं जानन्ति। अतः ब्रह्मविदः विदुः। ततः तस्मात् अस्तित्ववेदनात् सः अन्येषां ब्रह्मविद्विज्ञेयो भवति। अस्तित्ववेदनात् अर्थात् अस्तित्वं वेदयति सः अथवा वेत्ति। अत एव सः अन्येषां ब्रह्मविदां तत्र विज्ञेयो भवति। अर्थात् ब्रह्मविदां विज्ञेयं किं ब्रह्म, एषः अपि इदानीं ब्रह्मरूपेण वर्तते इत्यतः अस्तित्वं विजानन् एषोऽपि ब्रह्मैव इति कृत्वा अन्येषां ब्रह्मविदां ज्ञानविषयो एषः भवति, विज्ञेयो भवति इत्यर्थः। तथा च सर्वप्रत्यग्भूतं ब्रह्म नाम सर्वात्मस्वरूपं ब्रह्म इत्यर्थः। अतः एवं रूपेण सर्वात्मत्वं ब्रह्मणः यः श्रुत्या उपपत्त्या च विजानाति सः तत्र ब्रह्मवित् एव भवति सः। तथा च यः ब्रह्मवित् सः अन्येषां ब्रह्मविदां विज्ञेयो भवति ब्रह्मरूपत्वादेव इत्यर्थः। पूर्णतां प्राप्नोति इत्यर्थः। इत्थं सन्तं विद्यमानब्रह्मस्वरूपेण परमार्थसदात्मापन्नम् एवं विदं विदुः ब्रह्मविदः। ततः तस्मात् अस्तित्ववेदनात् सः अन्येषां ब्रह्मविद्विज्ञेयो भवति इत्यर्थः। अथवा इत्युक्ते असन्नेव स भवति इत्युक्तम्। असन्नेव नाम तत्र तुच्छसमः भवति सः, असत्समः भवति इति व्याख्यातम्। एवं रूपेण असत्समत्वं कथं भवितुमर्हति तस्य, यतः सः विद्यमान एव इति अस्मारस्यात् व्याख्यानान्तरम् उच्यते। अथवा यो नास्ति ब्रह्म इति मन्यते स सर्वस्यैव सन्मार्गस्य वर्णाश्रमादि व्यवस्थालक्षणस्य अश्रद्धधानतया नास्तित्वं प्रतिपद्यते अब्रह्म प्रतिपत्त्यर्थत्वात् तस्य। व्याख्यानान्तरम् उच्यते लोकबुद्ध्या। लोके असत् सत् इति शब्दस्य प्रयोगः कुत्र वर्तते? सदित्युक्ते सन्तमेनं ततो विदुरिति। सन्त इति शब्दः बहुत्र वर्तते। साधुकर्म यः करोति सज्जनः सः सन् इत्युच्यते, सन्त इति शब्देन उच्यते। असन् इत्युक्ते कोऽर्थः भवति? असाधु इत्यर्थः इति लोके वर्तते। तर्हि यः ब्रह्म वर्तते इति चिन्तयति सः साधुः, ब्रह्म नास्ति इति यः चिन्तयति स असाधुर्भवति। कथं? केवलं ब्रह्म नास्ति इति चिन्तनेन कथम् असाधुर्भवति सः? तदुच्यते।
तदेव आरम्भः। अथवा यो नास्ति ब्रह्म इति मन्यते सः सर्वस्यैव सन्मार्गस्य वर्णाश्रमादिव्यवस्थालक्षणस्य अश्रद्धदानतया नास्तित्वं प्रतिपद्यते। नास्तित्वं प्रतिपद्यते। यः ब्रह्म नास्तीति चिन्तयति सः नास्तिको भवति। कथं? ब्रह्म नाम जगत्कारणम् इत्युच्यते। जगत्कारणं किञ्चित् नास्तीति यः प्रतिपद्यते सर्वमिदम् आकस्मिकम् इति सः चिन्तयेत्। सर्वस्य इदानीं निराश्रयत्वं, शून्यत्वं, अतात्विकत्वं सर्वस्यापि परिकल्पितं स्यात् तेन। यदा एवं रूपेण निराश्रितं जगत् तदानीमत्र प्रमाणप्रमेयव्यवहाराः अपि न भवन्ति। तत्रापि नियमः न भवितुमर्हति, कुत्रापि नियमः न भवितुमर्हति तदानीं। तर्हि सर्वेषामपि नियमानाम् उल्लङ्घनं सः करोति। कुतः? यतः कश्चन ईश्वरो नास्तीति यः चिन्तयति, यथा इदानीं जीवनेपि, लौकिकजीवनेपि यदि नियमाः केचन न भवन्ति तर्हि यथा कथञ्चित् स्वेच्छया व्यवहारः भवति। नियमाः सन्ति, दण्डः दीयते राज्ञा इत्यत एव सर्वाः अपि प्रजाः नियमिताः सन्तः स्वस्वकार्याणि कुर्वन्ति। भीषास्माद्वातः पवते, भीषोदेति सूर्यः, भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चमैति इति स्वयं श्रुतिरपि वदति। आत्मा इति कश्चन वर्तते इति कृत्वैव सर्वेपि तत्तत् कार्याणि कुर्वन्ति इत्यनेन किं सूचितं भवति? यदि कश्चन नियमः, यदि कश्चन कर्ता, नियन्ता, ईश्वरः वर्तते इति यः चिन्तयति स एव नियमानां पालनं करोति। अन्यथा सः स्वेच्छाचारी भवति। स्वेच्छया प्रवृत्तः सन् सः सर्वान् नियमान् उल्लङ्घयति। के नियमाः सन्ति? तत्तद्वर्णीयानां, आश्रमे ये वर्तन्ते तेषां, एवमेव तत्तदवस्थायाम् इत्येवं रूपेण वर्णाश्रमव्यवस्था या वर्तते, अथवा ये केऽपि नियमाः लोके श्रेयःप्राप्त्यर्थं वर्तन्ते काले काले, तेषां सर्वेषामपि नियमानाम् उल्लङ्घनं सः करोति। कुतः? स्वेच्छा तस्य सम्भवति। कुतः? ईश्वरे तस्य इच्छा, इदानीम् ईश्वराभावः तस्य निश्चितः। यदि ईश्वरः कश्चन नियन्ता नास्ति इति चिन्तयति सः तदानीं नास्तिको भवितुमर्हति। अतः वर्णाश्रम सर्वस्यैव सन्मार्गस्य इत्युक्तं। सन्मार्गाः तत्तत्काले ये भवन्ति ते सर्वेपि अत्र सङ्गृहीताः भवन्ति। केवलम् अत्र द्योतनार्थं वर्णाश्रमादिव्यवस्था इत्युक्तं। तथा च वर्णाश्रमा नाम तत्तत्काले आश्रमे तत्तदवस्थायाम् इत्यर्थः। क्रियमाणकर्माणि यानि भवन्ति तानि सर्वाण्यपि सः अकृत्वा अकर्तव्यानि यानि वर्तन्ते, लोकविरुद्धं, वेदविरुद्धं, शास्त्रविरुद्धं, तत्सर्वं सः अहितम् आचरन् अनर्थं प्राप्नोति। अतः तत्र व्यवस्थालक्षणस्य अश्रद्धदानतया तत्र श्रद्धां न धरति सः। अतः नास्तित्वं प्रतिपद्यते। तथा च ब्रह्मणः असत्त्वकल्पनया कः दोषः भवति? नास्तित्वम् इति दोषः। तथा च नास्तिक्यम् इति दोषः। नास्तित्वं प्रतिपद्यते, अब्रह्मप्रतिपत्त्यर्थत्वात् तस्य। ब्रह्म इति किञ्चित् नास्ति इति चिन्तयति खलु, ब्रह्मणः अभावबुद्ध्या एव सर्वविषयक अभावबुद्धिः तस्य भवति। अत एव नास्तिक्यबुद्धिः नाम अश्रद्धधानः सः भवति सर्वत्रापि। तदानीं किम्? अतः नास्तिकः सः असन् असाधुरुच्यते लोके। तर्हि लोके ते गर्हिताः भवन्ति। गर्हिताः इत्युच्यन्ते, गर्हिता नाम अत्यन्तं तिरस्कृताः। ये तत्र लौकिकानपि नियमान् न जानन्ति, न श्रद्धदानाः भवन्ति। अनन्तरं वैदिकमार्गेऽपि प्रवृत्ताः न भवन्ति, शास्त्रोक्तमार्गेऽपि प्रवृत्ताः न भवन्ति। ते अत्यन्तं गर्हिताः इति प्रसिद्धाः लोके। लोकः एव तादृशान् जनान् तिरस्करोति। तथा च लोकः किं वदति? स अत्यन्तं नास्तिकः, अत्यन्तम् असाधुः इति वदति। तर्हि एतादृशव्यवहारविषयत्वं प्राप्नोति सः, अत्यन्तम् असाधु, अत्यन्तम् असन् इति लोकेन यथा व्यवहारः भवति तथा सः अनुतिष्ठति। तथा च असन्निति व्यवहारविषयत्वं प्राप्नोति इति असन्नेव स भवति इति लौकिकदृष्ट्यापि व्याख्यातुं शक्यते। तथा च अतो नास्तिकः सः असन् असाधुरुच्यते लोके। सकलविध श्रेयो मार्गान् तिरस्कुर्वन् सः असाधुर्भवति। तद्विपरीतः
तत्र द्वितीयव्याख्याने द्वितीयकल्पः अस्ति ब्रह्मेति चेद्वेद इति कल्पः। तत्र कथं तद्विपरीतः सन् यः अस्ति ब्रह्मेति चेद्वेद सन् भवति। सन् भवति इत्यस्य आशयः कः इति अग्रे ज्ञायते। कः सन् भवति? यः ब्रह्म अस्तीति वेद, यः ब्रह्म अस्तीति दृढतया विश्वसिति सः सन् भवति। सन् भवति नाम कोऽर्थः? सः तद्ब्रह्म प्रतिपत्तिहेतुं सन्मार्गं वर्णाश्रमादि व्यवस्थालक्षणं श्रद्धानतया यथावत् प्रतिपद्यते। अर्थात् सः सन्मार्गाः ये भवन्ति तान् अनुसरन् सः श्रेयः प्राप्नोति, तथा च तत्र श्रद्धानः सः भवति। किञ्चित् धर्मः अधर्मः भगवान् अस्ति, एवमेव कश्चन ईश्वरः वर्तते, अस्माकं कर्मकारणादेव कर्मवशादेव वयम् एवं जन्म प्राप्तवन्तः सन्ति, अद्य अनुभूयमान सुखदुःखयोः कारणं पूर्वजन्मनि कृत पापपुण्यादिकर्माण्येव इति यः दृढतया श्रद्धत्ते स एव पुण्यकार्यं कर्तुं धर्मकार्यं कर्तुं प्रवर्तते, धर्ममार्गे प्रवर्तते। तेन धर्ममार्गे प्रवर्तनेन सः श्रेयः प्राप्तुं शक्नोति। चित्तशुद्धिद्वारा ज्ञानमार्गे गच्छन् श्रेयः प्राप्नोति। किन्तु यः यावज्जीवं सुखं जीवेत् भस्मीभूतस्य देहस्य पुनरागमनं कुतः इति पुनर्जन्मनि विश्वासो नास्ति। गुरु वेदान्तवाक्येषु विश्वासो नाचरणं करोति, तदानीं शुनिचैव श्वपाके च इत्यादि रूपेण सः अविविक्तः भवति। नाम ज्ञानिनः अवस्था भिन्ना। तत्र शुनां तत्त्वदृशाञ्चैव को भेदो अशुचिभक्षणे इति पञ्चदश्यां तत्र उक्तं। नाम सः ज्ञानी भूत्वापि यथेच्छाचरणं करोति, तदानीं शुनां तत्त्वदृशाञ्चैव को भेदः? अतः तत्त्वदृशापि यथेच्छाचरणं न कर्तव्यमिति ब्रह्मज्ञानिनामपि स्वेच्छाचारस्य निषेधः कृतो वर्तते। तर्हि एषः तु अज्ञात्वा सर्वं तत्र किं यद्यन्न कर्तव्यं निषिद्धं कर्म तत्सर्वम् अनुतिष्ठति चेत् अवश्यमेव सः पतितो भविष्यति। अतः असद्ब्रह्मेति वेद चेत् असन्नेव स भवति। अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुः। विदुः नाम तद्विपरीतः सन् यः अस्ति ब्रह्म इति चेद्वेद सः तद्ब्रह्म प्रतिपत्तिहेतुं सन्मार्गं वर्णाश्रमादिव्यवस्थालक्षणं श्रद्धानतया तस्मिन् मार्गे श्रद्धाम् आदधानः यथावत् प्रतिपद्यते, यथावत् ब्रह्म प्रतिपद्यते इत्यर्थः। यस्मात् ततः तस्मात् सन्तं साधुमार्गस्थमेनं विदुः साधवः। तर्हि लोके ये साधवः वर्तन्ते ते एव प्रमाणभूताः। ते सन्तः परीक्ष्यान्यतर भजन्ते इति न्यायेन सन्तः सज्जनाः साधवः ये वर्तन्ते ते एव साधुकर्म असाधुकर्म इति विवेक्तुं शक्नुवन्ति। तेषां तत्र आदरविषयत्वं प्राप्नोति एषः। अतः तस्मात् सन्तं साधुमार्गः, सन्तं नाम कोऽर्थः? साधुमार्गस्थम् इत्यर्थः। साधुमार्गस्थम् एनं जानन्ति साधवः, एषः साधुरस्ति, साधुकर्म करोति, साधुकर्मा वर्तते इत्येवं रूपेण साधुभिः साधुशब्दवाच्यः एषः भवति। तस्मात् अस्तीत्येव ब्रह्म प्रतिपत्तव्यम् इति वाक्यार्थः। अतः अस्मिन् विषये ब्रह्म वर्तते न वा इत्यस्मिन् विषये संशयो न कार्यः इति दार्ढ्यार्थं पुनरुक्तं प्रकारान् विधान्तरेण उक्तं श्रुत्या। यद्यपि सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेनैव ब्रह्मणः अस्तित्वं प्रतिज्ञातमासीत्, तस्य पुनः इदानीम् अधिकारिणां तथा पुनः संशयः उदेतुं शक्यते इति कृत्वा न्यायेनापि एतत् प्रतिपाद्य दार्ढ्यं सम्पादितमस्ति। तथा च असन्नेव स भवति, असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति इति जातम्। इदानीं तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो प्रश्नाः उता विद्वानमुं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता इति प्रश्नः। तस्य पूर्वस्य विज्ञानमयस्य एषः एव शरीरे विज्ञानमये भवः शारीरः आत्मा। कोऽसौ
य एष आनन्दमयः आनन्दमयः इति कश्चन वर्तते सः तस्यैष एव शारीरः तस्यैष नाम पूर्वस्य विज्ञानमयस्य शारीरः आत्मरूपेण विद्यमानः शारीरः आत्मा कः आनन्दमयः इति तदेव उक्तं कोऽसौ य एष आनन्दमयः तं प्रति न अस्ति आशङ्का नास्तित्वे इदानीं तर्हि एवम् उक्त्वा अस्ति चेत् ब्रह्म वेद इत्यादि तत्र संशयं प्रकटीकृत्य ततः परं तस्यैषैव शारीरात्मा यः पूर्वस्य इति उक्तत्वात् आनन्दमयविषयक एव अयं संशयः इति भवतु इति शङ्का तदानीमुच्यते आनन्दमयः अस्ति न वा इति कस्यापि शङ्का एव नोदेति कुतः आनन्दमयस्य प्रत्यक्षविषयत्वात् प्रत्यक्षेणैव सर्वोऽपि आनन्दमयमनुभवति अतः आनन्दमयस्य विषये एवम् अस्ति न वा इति शङ्का तु न भवितुमर्हति तं प्रति नास्ति आशङ्का नास्तित्वे यथा ब्रह्म अस्ति न वा इति नास्तित्वे आशङ्का न तथा आशङ्का अस्य भवितुमर्हति कस्य आनन्दमयस्य विषये नास्ति आशङ्का नास्तित्वे ब्रह्मणि कथं तर्हि अपोढ सर्वविशेषत्वात् तु ब्रह्मणः नास्तित्वं प्रत्याशङ्का युक्ता अपोढ सर्वविशेषत्वात् सर्वे विशेषाः प्रत्यस्तमिताः इत्युक्तं निर्विशेषत्वादेव नाम निर्गुणत्वात् निष्क्रियत्वात् एवं खलु अतः एवं रूपेण सर्वे विशेषाः निषिद्धाः ब्रह्मणि इत्यतः अपोढ सर्वविशेषत्वात् तु अपोढ सर्वविशेषो नाम विनिर्गत सर्वविशेषाः इत्यर्थः अपोढ सर्वविशेषत्वात् तु ब्रह्मणः नास्तित्वं प्रत्याशङ्का युक्ता ब्रह्मणः विषये तु एवम् आशङ्का भवितुमर्हति यतः लोकः यैः कश्चन पदार्थो वर्तते इति जानाति स एव अत्र नास्ति कः कश्चन विशेषः लोके लोकैः नाम जनैः कथं कश्चन पदार्थो वर्तते इति विश्वासः क्रियते यतः व्यवहारविषयत्वं तत्र भवति व्यवहारविषयत्वं नाम शब्दव्यवहारविषयत्वं वा अथवा क्रियाविषयत्वं वा एतत् सर्वं तत्र भवति एवं ब्रह्मणि नास्ति इत्यतः ब्रह्मणः विषये तु एवम् आशङ्का युक्ता एव इतोपि आशङ्कायाः कारणहेत्वन्तरमुच्यते सर्वसामान्याच्च ब्रह्मणः यस्मादेवम् अतः तस्मात् यस्मात् सर्वसामान्यं ब्रह्म सर्वसामान्यं नाम कोऽर्थः सर्व जगतः सर्वस्यापि जगतः अधिष्ठानरूपत्वेन समं ब्रह्म न केवलं तत् ब्रह्म सर्वत्र सूत्रे मणिगणा इव इति न्यायेन सर्वत्र ओतं प्रोतम् इति कृत्वा सर्वत्र वर्तते ब्रह्म अतएव विशेषेण न ज्ञायते सर्वत्र समानतया वर्तते तस्य ब्रह्मणः विशेषः कोऽपि नास्ति अतएव विशेषः नानुभूयते इत्यतः एव नाम केवलं समानतया वर्तते इत्येतावता तस्य विशेषतया प्रतिपत्तिः न भवति अतएव विशेषप्रतिपत्त्यभावः तस्य वर्तते इति कृत्वा यस्मादेवं यतः एवं रूपेण ब्रह्म वर्तते सर्वसमं ब्रह्म विशेषः कोऽपि नानुभूयते अतः इत्युक्ते अतः अनुप्रश्नः इति मन्त्रे विद्यमान अतः अत्र स्वीकृतः अतः नाम तस्मात् किं तस्मात् अथ अनुप्रश्नः अथातो अनुप्रश्नः इति अस्ति अतः यस्मात् एवं ब्रह्म सर्वसमं सर्वप्रत्यस्तमितविशेषरूपम् अतः किम् अथ अनुप्रश्नाः भवन्ति अथ नाम अनन्तरम् अनुप्रश्नाः अथातो अनुप्रश्नाः उता विद्वान् लोकं प्रेत्य कश्चन गच्छति इति प्रथमः प्रश्नः तत्र उच्यते अथ अनन्तरं श्रोतुः शिष्यस्य अनुप्रश्नाः भवन्ति कं प्रति आचार्योक्तिमनु इत्युक्ते यदा आचार्यः अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति इत्यादि उपदेशः कृतः ततः परं शिष्यस्य नाम आचार्यमनुशिष्यस्य संशयाः भवन्ति आचार्योक्त्यनन्तरं समनन्तरम् एते प्रश्नाः अनुप्रश्नाः इत्युच्यन्ते आचार्योक्तिमनु ये सन्देहाः भवन्ति ते सन्देहाः अनुसन्देहाः अथवा अनुप्रश्नाः तथा च इदानीं शिष्येण प्रश्नः क्रियते कः प्रश्नः
सामान्यं ब्रह्म इत्युक्तं। तर्हि सर्वेष्वपि ओतप्रोतं च ब्रह्म, सर्वसाधारणं च ब्रह्म, तस्मिन् वैषम्यनिर्घृण्यादिशङ्का अपि कर्तुं न शक्या, अथवा पक्षपातत्वादिकं तु न भवति। अत एव ब्रह्म समम्। यदि ब्रह्म समम् तर्हि ये ब्रह्म जानन्ति ते एव ब्रह्म प्राप्नुवन्ति इति तत्र आदौ प्रतिज्ञातम्। ब्रह्मविद् आप्नोति परम् इत्यत्र किं प्रतिज्ञातम्? यः ब्रह्म जानाति स एव परं प्राप्नोति। इदानीमपि ब्रह्म अस्तित्वेन यः जानाति स एव सन्तमेनं ततो विदुः इत्युक्तम्। इदानीं प्रश्नः, ब्रह्म सर्वसमं खलु? अत एव यदा विद्वान् कश्चन ब्रह्म प्राप्नोति सर्वसमत्वादेव अविदुषः अपि ब्रह्म प्राप्तिः भवितुमर्हति खलु? कुतः? यतः इदानीं ब्रह्मणः तु भेदो नास्ति, ब्रह्म सर्वसमम्। सर्वसमञ्चे यथा विद्वान् ब्रह्म प्राप्नोति तद्वत् अविद्वान् अपि ब्रह्म प्राप्नोति न वा इति संशयः भवति। तदेव प्रथमः संशयः। उत अविद्वान् अमुं लोकं प्रेत्य कश्चन गच्छति न वा इति संशयः। तदेव प्रथमः प्रश्नः। तत्र प्रश्नद्वयमस्ति इति एकं व्याख्यानम्, एकैव प्रश्नः इति द्वितीयं व्याख्यानम्। तत्र पश्यन्तु, सामान्यं हि ब्रह्म आकाशादिकारणत्वात् विदुषः अविदुषश्च। तत्र शिष्यस्य इयं शङ्का कुतः उत्पद्यते? अविदुषः अपि ब्रह्म प्राप्तिः इति विषये शङ्का कुतः? तदुच्यते सामान्यं हि ब्रह्म, पूर्वमुक्तं सर्वसामान्यं ब्रह्म यथा सर्वेषु घटेषु समानतया मृत्तिका वर्तते, तद्वत् सर्वसमानत्वादेव ब्रह्मणः सर्वकारणत्वादेव सर्वसामान्यं जातम्। अतः सामान्यं हि ब्रह्म आकाशादिकारणत्वाद् विदुषो अविदुषश्च। कारणत्वेनापि ब्रह्मणः सर्वसमत्वं, व्यापकत्वेन कारणत्वेन ब्रह्मणः सर्वसमत्वं। कथम्? आकाशादिकारणत्वाद् विदुषः अविदुषश्च। आकाशादीनामपि ब्रह्म कारणं वर्तते। अतः ब्रह्म समम्। कयोः समम्? विदुषः अविदुषश्च। इदानीम् आकाशाद्वायुः वायोरग्निः, आत्मना आकाशः सम्भूतः, आकाशाद्वायुः वायोरग्निः अग्निरापः, अद्भ्यः पृथिवी, पृथिव्या ओषधयः, ओषधीभ्यो अन्नम्, अन्नात् पुरुषः। तर्हि पुरुषशब्देन अत्र विद्वान् अपि उच्यते अविद्वान् अपि उच्यते। तर्हि विद्वदविदुषोः उभयोरपि कृते ब्रह्म समानम्। तर्हि इदानीं विद्वान् ब्रह्म प्राप्नोति इत्युक्ते अविद्वान् अपि ब्रह्म प्राप्नोति इत्येव अर्थः भवति। अतः इदानीं संशयः, यथा विद्वान् ब्रह्म प्राप्नोति तादृशब्रह्मणः सर्वसमत्वादेव हेतोः अविद्वान् अपि ब्रह्म प्राप्नोति न वा इति संशयः उत्पन्नः। सामान्यं हि ब्रह्म आकाशादिकारणत्वाद् विदुषो अविदुषश्च। यथा सृष्टिक्रमम् अवलोकयामः तदानीमपि आकाशादिकारणं यद्ब्रह्म तद्ब्रह्म विद्वदविदुषोः उभयोरपि समानकारणत्वेन श्रुतमस्ति। अतः विद्वदविदुषोः सामान्यं कारणं, तस्मात् अविदुषोऽपि ब्रह्म प्राप्तिराशङ्क्यते उतापि इति। तस्मात् अविदुषः यथा विद्वान् प्राप्नोति तद्वत् अविद्वान् अपि ब्रह्म प्राप्नोति न वा उतापि इति। उता विद्वान् लोकं प्रेत्य इति इत्यर्थः। तत्र कथम्? उत अविद्वान् अमुं लोकं प्रेत्य इति पदानि सन्ति। तत्र अविद्वान्, अविद्वान् नाम यः ब्रह्म न जानाति सः। अमुं लोकम्, अत्र अमुं लोकम् इत्युक्ते ब्रह्म उच्यते। लोकः, अत्र लोकशब्देन सामान्यः लोकः न उच्यते, अपि तु लोकनं लोकः इति व्युत्पत्त्या चैतन्यैकरसमेव उच्यते। प्रज्ञानघनं ब्रह्म उच्यते लोकशब्देन। तथा च अत्र अविद्वान् अमुं लोकं प्राप्नोति न वा। अमुं लोकं नाम ब्रह्मैव लोकः, ब्रह्मलोकः इत्युच्यते अन्यत्र। तद्वत् ब्रह्मरूपं लोकम् अथवा ब्रह्मरूप आनन्दैकरसं प्राप्नोति न वा। अविद्वान् अमुं लोकं परमात्मानम्, अतः लोकशब्दस्य अत्र परमात्मा इत्यर्थः, तादृशपरमात्मानम् इतः प्रेत्य कश्चन। अर्थात् उत अविद्वान् अमुं लोकं प्रेत्य, प्रेत्य नामको अर्थः मरणानन्तरं, प्रकृष्टम् इतः गतः इत्यर्थः प्रेतः। तर्हि प्रेत्य नामको अर्थः मरणानन्तरं कश्चन गच्छति, कश्चन गच्छति न वा इत्यर्थः। कश्चन गच्छति न वा।
गच्छति नाम प्राप्नोति न वा इत्यर्थः। चन शब्दः अप्यर्थे, कश्चन नाम कोऽपि इत्यर्थः। चन शब्दस्य अपि इत्यर्थः। तदानीं किं जातं, कः अपि कोऽपि, कोऽपि गच्छति न वा अविद्वान्, नाम अविद्वानपि गच्छति प्राप्नोति न वा, यथा विद्वान् प्राप्नोति तद्वद् अविद्वानपि ब्रह्म प्राप्नोति न वा, किं वा न गच्छति, तदेव प्राप्नोति उत न प्राप्नोति इति प्रश्नद्वयम्। गच्छति किं वा न गच्छति इति द्वितीयोऽपि प्रश्नः द्रष्टव्यः। तत्र यद्यपि तत्र गच्छति इति तावदेव वर्तते, किं गच्छति इति एकः एव प्रश्नः वर्तते, किन्तु अस्माभिः उदाहरणार्थं यथा उच्यते विष्णुमित्रः तत्र देवालयं प्राप्नोति गच्छति इति तावदेव नोच्यते, गच्छति न वा इत्युच्यते। संशयः यत्र भवति, प्रश्नः यत्र भवति, तदानीम् एकविषयककोटिद्वय विषयकसंशय ज्ञानं खलु तत्, अतः विरोधः। अत एव समानविषयककोटिद्वय उपस्थापकवाक्यद्वयं तत्र स्यात्। तर्हि विष्णुः देवालयं गच्छति इत्यत्र एका कोटिः, विष्णुः देवालयं न गच्छति इति एका कोटिः। तर्हि एकविषयक विरुद्ध कोटिद्वय प्रतिपादकवाक्यद्वयं प्राप्तम्, अतः संशयवाक्यमिदम् इति ज्ञायते। तद्वदत्रापि तत्र उत अविद्वानमं लोकं प्रेत्य कश्चन गच्छति उत न गच्छति इति वाक्यद्वयम् अस्माभिः कल्पनीयम्। कुतः तथा कल्पने को हेतुः, अनुप्रश्नाः इति बहुवचनात्। तत्र अनुप्रश्नाः इति बहुवचनं श्रूयते, तत्र अथातो प्रश्नाः इति बहुवचनमस्ति। अतः अत्र तु वस्तुतः प्रश्नद्वयमेव दत्तं, तर्हि एकैकस्मिन्नपि प्रश्ने प्रश्नद्वयं कल्पनीयम्, अर्थात् प्रश्नचतुष्टयम् अस्माभिः सम्पादयितुं शक्यते। गच्छति न गच्छति इति प्रश्नद्वयं जातम्। एवमेव अग्रेपि पुनः एकः प्रश्नः तत्रापि प्रश्नद्वयं कल्पनीयं, विभज्य कल्पनीयं। तदानीं बहुवचनम् अथातोऽनुप्रश्नाः इत्यत्र विद्यमान बहुवचनस्य व्यवस्था भवति इति प्रथमं व्याख्यानमिदं। द्वितीयमपि व्याख्यानं वर्तते, प्रथमम् एवं व्याख्यायते। तथा च बहुवचनस्य व्यवस्था एवं कर्तुं शक्या, प्रश्नस्यैव विभज्य व्याख्यानं कर्तुं शक्यते। तथा च बहुवचनात् विद्वांसं प्रति अन्यौ प्रश्नौ, तथा च अविद्वांसं प्रति इदानीं प्रश्नद्वयं प्राप्तम्। एवमेव अग्रिमवाक्ये विद्वांसं प्रति एवमेव विभज्य पृच्छामश्चेत् तदानीं प्रश्नद्वयं प्राप्यते, आहत्य प्रश्नचतुष्टयं प्राप्यते। तथा च बहुत्वं यत् तत्र प्रदर्शितं तत् सिद्ध्यति। अद्य अत्र भवतु, प्रश्नानां विवरणं श्वः क्रियते। संशयाः सन्ति वा? नमो नमः महोदय। हा, प्रश्नः एकः अस्ति वा द्वयमस्ति, को भेदः? प्रश्ने वा? भवान् उक्तवान् प्रश्नद्वयं स्यात्, एकः स्यात्, तत्र तात्पर्यं तु समानमस्ति न? अर्थः समानः इत्युक्ते इदानीं रमेशः देवालयं गच्छति इति पृच्छ्यते। गच्छति इत्यस्य आशयः न वा इत्यपि तत्र योजितो भवति, यतः संशयः खलु। प्रश्नो नाम कः भवति? सन्दिग्धः प्रश्नः भवति। सन्दिग्धो नाम संशयः इत्यर्थः। संशयः तस्य लक्षणं किं भवति? समानविषयक विरुद्ध कोटिद्वयप्रकारक ज्ञानं तत्। तदानीम् अस्ति नास्ति इति विरुद्ध ज्ञानद्वयं यस् एकस्मिन् विषये उत्पद्यते चेत् तदानीं तस्य संशयत्वम् उच्यते। इदानीम् अस्माभिः यद्यपि श्रुतौ, अत्र का समस्या इति चेत् श्रुतौ तु केवलं गच्छति इति प्रश्नः कृतः, अनन्तरं विद्वांसं प्रत्यपि गच्छति इति प्रश्नः कृतः। इदानीम् अविद्वांसं प्रति एकः प्रश्नः, विद्वांसं प्रति एकः प्रश्नः इति यदि गृह्यते, तदानीम् आरम्भे श्रुत्या एव बहुवचनान्ततया अनुप्रश्नाः इति बहुवचनान्ततया निर्दिष्टमस्ति। तदानीं द्विवचनं वस्तुतः भवेत् खलु, द्विवचनं भवेत्, यतः प्रश्नद्वयमेव इति यदि स्वीक्रियते तर्हि इदानीं बहुवचनं श्रूयते। श्रूयमाणस्य बहुवचनस्य व्यवस्था कथं कर्तव्या इति चेत् संशयः इति कृत्वा प्रश्नचतुष्टयम् अस्माभिः कल्पनीयम्। गच्छति इत्युक्ते अर्थः गच्छति न वा इत्येव अर्थः। एवमेव अविदुषः पक्षे प्रश्नद्वयं, विदुषः पक्षे प्रश्नद्वयम् आहत्य प्रश्नचतुष्टयं जातं। तथा च
अनुप्रश्नाः इति वाक्ये एव विद्यमान बहुवचनं सार्थकं भवति इति। अतः अस्तु, नाम उत्तराणि अपि बहूनि सन्ति वा? उत्तराण्यपि इदानीं गच्छति न वा इति इत्यस्य उत्तरम् एकमेव भवितुमर्हति। संशयस्तु कोटिद्वयं भवति खलु। किन्तु इदानीम् उदाहरणार्थं स्थाणुर्वा पुरुषो वा, तत्र स्थाणुरस्ति वा पुरुषो अस्ति वा इति प्रश्नः। अत्र तु प्रश्नद्वयम् अस्ति खलु। उत्तरं किं? स्थाणुरेव वर्तते। उत्तरम् एकमेव। एवम् एकस्य निराकरणं क्रियते। अस्तु, धन्यवादः महोदय। अन्येषां प्रश्नः अस्ति वा? छात्रापि प्रष्टुं शक्नुवन्ति, वक्तुं च शक्नुवन्ति। अस्तु तर्हि श्वामिलः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। धन्यवादः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।